चकारान्तः पुल्लिङ्गः जलमुच् शब्दः। चकारान्तः पुल्लिङ्गः जलमुच् शब्दः। जलमुक् जलमुचौ जलमुचः। जलमुक् जलमुचौ जलमुचः। हे जलमुक् हे जलमुचौ हे जलमुचः। हे जलमुक् हे जलमुचौ हे जलमुचः। जलमुचं जलमुचौ जलमुचः। जलमुचं जलमुचौ जलमुचः। जलमुचा जलमुग्भ्यां जलमुग्भिः। जलमुचा जलमुग्भ्यां जलमुग्भिः। जलमुचे जलमुग्भ्यां जलमुग्भ्यः। जलमुचे जलमुग्भ्यां जलमुग्भ्यः। जलमुचः जलमुग्भ्यां जलमुग्भ्यः। जलमुचः जलमुग्भ्यां जलमुग्भ्यः। जलमुचः जलमुचोः जलमुचां। जलमुचः जलमुचोः जलमुचां। जलमुचि जलमुचोः जलमुक्षु। जलमुचि जलमुचोः जलमुक्षु। एवं पयोमुच् सुवाच् इत्यादयः शब्दाः। जकारान्तः पुल्लिङ्गः वणिज् शब्दः। जकारान्तः पुल्लिङ्गः वणिज् शब्दः। वणिक् वणिजौ वणिजः। वणिक् वणिजौ वणिजः। हे वणिक् हे वणिजौ हे वणिजः। हे वणिक् हे वणिजौ हे वणिजः। वणिजं वणिजौ वणिजः। वणिजं वणिजौ वणिजः। वणिजा वणिग्भ्यां वणिग्भिः। वणिजा वणिग्भ्यां वणिग्भिः। वणिजे वणिग्भ्यां वणिग्भ्यः। वणिजे वणिग्भ्यां वणिग्भ्यः। वणिजः वणिग्भ्यां वणिग्भ्यः। वणिजः वणिग्भ्यां वणिग्भ्यः। वणिजः वणिजोः वणिजां। वणिजः वणिजोः वणिजां। वणिजि वणिजोः वणिक्षु। वणिजि वणिजोः वणिक्षु। एवं भिषज हुतभुज ऋत्विज इत्यादयः शब्दाः। तकारान्तः पुल्लिङ्गः मरुत् शब्दः। तकारान्तः पुल्लिङ्गः मरुत् शब्दः। मरुत् मरुतौ मरुतः। मरुत् मरुतौ मरुतः। हे मरुत् हे मरुतौ हे मरुतः। हे मरुत् हे मरुतौ हे मरुतः। मरुतं मरुतौ मरुतः। मरुतं मरुतौ मरुतः। मरुता मरुद्भ्यां मरुद्भिः। मरुता मरुद्भ्यां मरुद्भिः। मरुते मरुद्भ्यां मरुद्भ्यः। मरुते मरुद्भ्यां मरुद्भ्यः। मरुतः मरुद्भ्यां मरुद्भ्यः। मरुतः मरुद्भ्यां मरुद्भ्यः। मरुतः मरुतोः मरुतां। मरुतः मरुतोः मरुतां। मरुति मरुतोः मरुत्सु। मरुति मरुतोः मरुत्सु। एवं भूभृत् इन्द्रजित् विश्वजित् ददत् दधत् इत्यादयः शब्दाः। तकारान्तः पुल्लिङ्गः धीमत् शब्दः। तकारान्तः पुल्लिङ्गः धीमत् शब्दः। धीमान् धीमन्तौ धीमन्तः। धीमान् धीमन्तौ धीमन्तः। हे धीमन् हे धीमन्तौ हे धीमन्तः।
हे धीमन् हे धीमन्तौ हे धीमन्तः धीमन्तं धीमन्तौ धीमतः धीमन्तं धीमन्तौ धीमतः धीमता धीमद्भ्यां धीमद्भिः धीमता धीमद्भ्यां धीमद्भिः धीमते धीमद्भ्यां धीमद्भ्यः धीमते धीमद्भ्यां धीमद्भ्यः धीमतः धीमद्भ्यां धीमद्भ्यः धीमतः धीमद्भ्यां धीमद्भ्यः धीमतः धीमतोः धीमताम् धीमतः धीमतोः धीमताम् धीमति धीमतोः धीमत्सु धीमति धीमतोः धीमत्सु एवं बुद्धिमत् धनवत् भगवत् कृतवत् इत्यादयः शब्दाः दकारान्तः पुल्लिङ्गः सुहृद् शब्दः दकारान्तः पुल्लिङ्गः सुहृद् शब्दः सुहृत् सुहृदौ सुहृदः सुहृत् सुहृदौ सुहृदः हे सुहृत् हे सुहृदौ हे सुहृदः हे सुहृत् हे सुहृदौ हे सुहृदः सुहृदं सुहृदौ सुहृदः सुहृदं सुहृदौ सुहृदः सुहृदा सुहृद्भ्यां सुहृद्भिः सुहृदा सुहृद्भ्यां सुहृद्भिः सुहृदे सुहृद्भ्यां सुहृद्भ्यः सुहृदे सुहृद्भ्यां सुहृद्भ्यः सुहृदः सुहृद्भ्यां सुहृद्भ्यः सुहृदः सुहृद्भ्यां सुहृद्भ्यः सुहृदः सुहृदोः सुहृदां सुहृदः सुहृदोः सुहृदां सुहृदि सुहृदोः सुहृत्सु सुहृदि सुहृदोः सुहृत्सु एवं दिविषद् शास्त्रविद् तमोनुद् इत्यादयः शब्दाः नकारान्तः पुल्लिङ्गः आत्मन् शब्दः नकारान्तः पुल्लिङ्गः आत्मन् शब्दः आत्मा आत्मानौ आत्मानः आत्मा आत्मानौ आत्मानः हे आत्मन् हे आत्मानौ हे आत्मानः हे आत्मन् हे आत्मानौ हे आत्मानः आत्मानम् आत्मानौ आत्मनः आत्मानम् आत्मानौ आत्मनः आत्मना आत्मभ्याम् आत्मभिः आत्मना आत्मभ्याम् आत्मभिः आत्मने आत्मभ्याम् आत्मभ्यः आत्मने आत्मभ्याम् आत्मभ्यः आत्मनः आत्मभ्याम् आत्मभ्यः आत्मनः आत्मभ्याम् आत्मभ्यः आत्मनः आत्मनोः आत्मनाम् आत्मनः आत्मनोः आत्मनाम् आत्मनि आत्मनोः आत्मसु आत्मनि आत्मनोः आत्मसु एवं ब्रह्मन् यज्वन् सुपर्वन् अध्वन् इत्यादयः शब्दाः नकारान्तः पुल्लिङ्गः गुणिन् शब्दः नकारान्तः पुल्लिङ्गः गुणिन् शब्दः गुणी गुणिनौ गुणिनः गुणी गुणिनौ गुणिनः हे गुणिन् हे गुणिनौ
हे गुणिनः हे गुणिन् हे गुणिनौ हे गुणिनः गुणिनं गुणिनौ गुणिनः गुणिनं गुणिनौ गुणिनः गुणिना गुणिभ्यां गुणिभिः गुणिना गुणिभ्यां गुणिभिः गुणिने गुणिभ्यां गुणिभ्यः गुणिने गुणिभ्यां गुणिभ्यः गुणिनः गुणिभ्यां गुणिभ्यः गुणिनः गुणिभ्यां गुणिभ्यः गुणिनः गुणिनोः गुणिनां गुणिनः गुणिनोः गुणिनां गुणिनि गुणिनोः गुणिषु गुणिनि गुणिनोः गुणिषु एवं करिन् धनिन् शशिन् इत्यादयः शब्दाः। तकारान्तः पुल्लिङ्गः महत् शब्दः महान् महान्तौ महान्तः महान् महान्तौ महान्तः हे महन् हे महान्तौ हे महान्तः हे महन् हे महान्तौ हे महान्तः महान्तं महान्तौ महतः महान्तं महान्तौ महतः महता महद्भ्यां महद्भिः महता महद्भ्यां महद्भिः महते महद्भ्यां महद्भ्यः महते महद्भ्यां महद्भ्यः महतः महद्भ्यां महद्भ्यः महतः महद्भ्यां महद्भ्यः महतः महतोः महतां महतः महतोः महतां महति महतोः महत्सु महति महतोः महत्सु नकारान्तः पुल्लिङ्गः राजन् शब्दः नकारान्तः पुल्लिङ्गः राजन् शब्दः राजा राजानौ राजानः राजा राजानौ राजानः हे राजन् हे राजानौ हे राजानः हे राजन् हे राजानौ हे राजानः राजानं राजानौ राज्ञः राजानं राजानौ राज्ञः राज्ञा राजभ्यां राजभिः राज्ञा राजभ्यां राजभिः राज्ञे राजभ्यां राजभ्यः राज्ञे राजभ्यां राजभ्यः राज्ञः राजभ्यां राजभ्यः राज्ञः राजभ्यां राजभ्यः राज्ञः राज्ञोः राज्ञां राज्ञः राज्ञोः राज्ञां राज्ञि राजनि राज्ञोः राजसु राज्ञि राजनि राज्ञोः राजसु एवं मूर्धन् तक्षन् सुनामन् पीवन् इत्यादयः शब्दाः। चकारान्तस्त्रीलिङ्गः वाच् शब्दः चकारान्तस्त्रीलिङ्गः वाच् शब्दः वाक् वाचौ वाचः वाक् वाचौ वाचः हे वाक् हे वाचौ हे वाचः हे वाक् हे वाचौ हे वाचः
वाचं वाचौ वाचः वाचं वाचौ वाचः वाचा वाग्भ्यां वाग्भिः वाचा वाग्भ्यां वाग्भिः वाचे वाग्भ्यां वाग्भ्यः वाचे वाग्भ्यां वाग्भ्यः वाचः वाग्भ्यां वाग्भ्यः वाचः वाग्भ्यां वाग्भ्यः वाचः वाचोः वाचां वाचः वाचोः वाचां वाचि वाचोः वाक्षु वाचि वाचोः वाक्षु